विश्वं त्वमीश्वरी देवी चराचरस्य शेषानयः पंसितुष्टारुष्टात् कामान् सकलानभीष्टान् त्वमाश्रितानां नराणां त्वमाश्रिताश्रयन्तं प्रयान्ति सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्विता मनस्यो मतप्रसादेन भविष्यति न संशयः प्रथमं शैलपुत्रे च द्वितीयं ब्रह्मचारिणे तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चम स्कन्दमादेति षष्ठं कात्यायनी च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवम सिद्धधात्री च नव दुर्गा प्रकृतः उक्तानि नामानि ब्रह्मणैव महात्मनः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः।